नमो नमः आयित्यभ्यो विसृतभ्यो नमो नमः स्वभ्यो विद्युभ्यो नमो नमः आसीनेभ्यः शयानेभ्यो नमो नमः सौभ्यो जागृतभ्यो नमो नमः षष्ठभ्यो दावभ्यो नमो नमः सभाभ्य सभावधिभ्यो नमो नमः अश्वेभ्यो अश्ववधिभ्यो नमः नमः व्याधनेभ्यो विविध्यन्तेभ्यो नमो नमः गणाभ्यो सर्वमधिभ्यो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यो नमो नमः भ्रातेभ्यो भ्रातपतिभ्यो नमो नमः गणेभ्यो गणपतिभ्यो नमो नमः विरूपेभ्यो विश्वरूपेभ्यो नमो नमः महाभ्यः क्षुल्लकेभ्यो नमो नमः हृदिभ्यो हृदयेभ्यो नमो नमः हृदयेभ्यः रथपतिभ्यो नमो नमः सेनाभ्यः सेनानिभ्यो नमो नमः क्षत्रुभ्यः सांग्रहितृभ्यो नमो नमः सक्षभ्यो रथकारेभ्यो नमो नमः कुलारेभ्यः कर्माणेभ्यो नमो नमः वंजिष्ठेभ्यो निषादेभ्यो नमो नमः शोर्ध्वधन्वकृतेभ्यो नमो नमः मृगयेभ्यो शनिभ्यो नमो नमः स्वभ्यो सपतिभ्यो नमः नमो भवाय च रुद्राय च नमः सर्वाय च वसुपते समानेन ग्रीवाय च गन्धाय च नमः कमर्दने जोक्तकेशाय च नमः सहस्राक्षाय च धन्वनाय च नमः गिरिशाय च विष्टाय च नमः मेढुष्टमाय च मते च नमः ह्रस्वाय च वामनाय च नमः बृहदे च वर्षीयते च नमः वृद्धाय समृद्धने च नमः अग्र्याय च प्रथमाय च नमः आसवे च आचराय च नमः शीघ्रयाय च देभ्याय च नमो वन्याय च वस्वन्याय च नमः श्रातस्याय च द्वेभ्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च भरजाय च नमः मध्यमाय च विकल्पाय च नमः जगन्याय च पत्न्याय च नमः स्वाभ्याय च प्रतिसर्याय च नमः याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमः मन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आददानाय च आसुरदाय च नमः सोराय च भवन्दते च नमः वर्मणे च वर्वदने च नमः बिल्मने च गवदने च नमः श्रोताय च श्रुतसेनाय च नमः दन्दभ्याय च न्याय च नमः दुष्टवे च ब्रह्मचाय च नमः देवताय च प्रेताय च नमः निषङ्गने च यदमने च नमः तीक्ष्णाय च आयतने च नमः स्वायुधाय च नमः विद्याय च विद्याय च नमः काट्याय च नेभ्याय च नमः सूर्याय सरस्याय नमः नाज्याय च वैसन्ताय नमः कूप्याय च वट्याय नमः वर्षाय च नमः मेघ्याय च विद्युत्याय नमः इन्द्रियाय च तप्याय नमः वाच्याय च रेश्म्याय नमः वास्तव्याय च वास्तवाय च हर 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 नमः सोमाय च रुद्राय नमः ताम्राय च अरुणाय च नमः सिंहाय च पशुपते च उग्राय च भीमाय च नमः अग्रेवदाय च सूर्यवदाय च नमः हन्त्रे ध्वनिङ्गे च नमः उच्चेभ्यो नमस्ताराय नमः शम्भवे च योभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च रुद्राय च नमस्तेत्याय च गौर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च वातरणाय च मातार्याय च राज्याय च नमः शत्याय च वैन्याय च नमः जगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः सुगुंसलाय च नमः क्षयणाय च नमः कवर्धनाय च वरस्याय च नमः गोष्ठ्याय च ब्रूयाय च नमः सर्प्याय च गेयाय च नमः काट्याय च वरट्याय च नमः अर्धयाय च नमः यस्प्याय च नमः पाकं संज्ञाय च रजस्याय च नमः शुष्क्याय च हृत्याय च नमः लोप्याय च लप्याय च नमः ऊर्म्याय च सौम्याय च नमः पन्याय च पर्णसज्जाय च नमः भगवानाय च प्रकृते च नमः आकृते च प्रकृते च नमः प्रकृतेभ्यो देवानागोर्देभ्यो नमः क्षीणकेभ्यो नमः उज्जवत्केभ्यो नमः आनरदेभ्यो नमः मेवत्केभ्यः अग्राभ्यान्नसत्पदे दरिद्रो निर्लोहिता येषां पुरुषाणाम् येषां वसूनां मा भेर्मानो मा येषां किञ्चनामतो याते रुद्रस्वातनो शिवाविश्वाहवसि शिवारुद्रस्य वैद्ययानमर्जीवसे नमागोरुद्राय प्रजयवर्धने क्षेत्रीराय नमः अस्मिन्महाजन्नवेन्दरिक्षे भवादि नीलग्रीवासितगण्डा सर्वा दक्षमाचराः नीलग्रीवासितगण्डा दिवगोरुद्रोपश्रिताः योक्षा सद्मजरा नीलग्रीवा विलोहिताः जय भूतानामधिपतयो वशगातकवर्तिनः यान्यशोद्यन्तपात्रेषुतोचरानो ये पदाम्बदरक्षैरप्रदायिविदः ये तीर्थानि प्रचरन्ते सृगावन्तो निषङ्गनः ये यथावन्तोषास्त्रयोजनमसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे दिविजे ये शामण्डं वातो वर्षमशमदत्तेभ्यो दश प्राचे दश दक्षिणा दश प्रजेशे दशोदिश दशोर्ध्वस्तेभ्यो नमस्ते नामनियन्त्रदेष्टायच्चनाद्वेष्टधम्मो जम्बे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षैर्मामृतात् यो रुद्राग्नायाप्सो वाचते श्रीरुद्राश्वापवरावेश तस्मै रुद्राय नमस्तु एते सहस्रमय संवाचा मृत्योर्मृत्यायन्तवे तान् यज्ञचमयान् सर्वान् जामहे मृत्युमे स्वाहा मृत्युमे स्वाहा तेनानाप्यायस सदा शिवो नमो रुद्राय मृत्युर्मे पाहि मम यजमान सदा कुटुम्बानां सर्वापमृत्युर्नश्यतु आयुर्भत्तामेषो वर्ततां दीर्घमायुः